எப்படி இந்த காலேஜ் யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாளோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராம் இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம், வேத பிரச்சாரம்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அமிச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே ஹர ஹர மகாதேவ. चतुर्थाष्टके चतुर्थोऽध्यायः। श्रीगुरुभ्यो नमः। हरिः ओम्। ऋतस्य गोपौ गोपावधि अधितिष्ठतः तिष्ठतो रथं सत्याधर्माना परमे सत्याधर्मानेति सत्यधर्माना परमे व्योमनि दिवि ओमनि यमत्र अत्र मित्रावरुणा वाथः अवाथो युवं तस्मै वृष्टिर्मधुमत् मधुमतिति मधुमत् पिन्वते दिवः दिव इति दिवः सम्राजाविति सम्राजौ अस्य भुवनस्य राजथो मित्रावरुणा विदथे स्वर्दृशेति स्वः दृशा वृष्टिं वां राधो अमृतत्वमित्यामृतत्वम् ईमहे द्यावा पृथिवी इति द्यावा पृथिवी विचारन्ति चलन्ति तन्यवाः तन्यव इति तन्यवाः सम्राजाविति सम्राजौ उग्रा वृषभा दिवः दिवस्पति पते पृथिव्याः पति इति पति पृथिव्या मित्रावरुणा विचर्षणि इति विचर्षणि चित्रेभिरभ्रैः उपातिष्ठतः तिष्ठथो रवं द्यां वर्षयथो असुरस्य माययेति माया वां मित्रावरुणा दिवि श्रिता सूर्याः सूर्यो ज्योतिश्चरति चित्रमायुधमित्यायुधं तमभ्रेण वृष्ट्या गोहतो दिवि पर्जन्यद्रप्सा मधुमन्त ईरते मधुमन्तयति मधुमन्तः ईरत इति ईरते तथा युञ्जते मरुतः शुभे सुखं
सुखं शूराः सुखमिति सुखं शूरो न मित्रावरुणा मित्रावरुणा गविष्टिषु गविष्टिष्विदिको इष्टिषु रजांसि चित्रा चित्रावि विचारन्ति चरन्ति तन्यवाः तन्यवो दिवः दिवः सम्राजा सम्राजा पजासा सम्राजेति सम्राजा पजासानः न वक्षतम् वक्षतमित्युक्षतम् वाचंसु समित्रावरुणो मित्रावरुणा विरापतीम् पर्जन्याः इरापतीमितीरापतीम् पर्जन्यश्चित्राम् चित्राम् वहदति वदति त्विषीमतीम् त्विषीमतीमिति त्विषीमतीम् अभ्रावहसत वसत मरुताः मरुतस्सु सुमायजा मायजात्याम् द्याम् वर्षयतम् वर्षयतमरुणाम् अरुणामारेपसम् अरेपसमित्यारेपसम् धर्माणामित्रावरुणा मित्रावरुणा विपश्चिता विपश्चिता व्रता विपश्चितेति विपश्चिता व्रता रक्षेथे रक्षेथे असुरस्य रक्षेथे इति रक्षेथे असुरस्य मायया माययेति मायया कृतेन विश्वम् विश्वम् भुवानम् भुवानम् विराजतः रारथः सूर्यम् सूर्यमाधत्तः आधत्तः धत्तो दिवि दिवि चित्र्यम् चित्र्यम् रथम् रथमिति रथम् वरुहुनम्बः वो ऋषादासम् ऋषादासमृचा ऋचा मित्रम् मित्रम् हवामहे हवामह जते हवामहे परिव्रजेव व्रजेव बाह्वोः व्रजेवेति व्रजा इव बाह्वो जगन्वांसा जगन्वांसा स्वर्णरम् स्वर्णरमिति स्वाहनरम् ता बाहवा बाहवा सुचेतुना सुचेतुना सुचेतुनेति सुचेतुना प्रयन्तम् यन्तमस्मै अस्मा अर्चाते अर्चादयत्यर्चाते शेवम् हि जार्यम् जार्यम् वाम् वाम् विश्वासु विश्वासु क्षासु क्षासु जोगुहुवे जोगोप इति जोगुहुवे यन्नूनम् नूनमस्याम् अस्याम् गतिम् मित्रस्य मित्रस्य यायाम् यायाम् पथा पथेति पथा अस्य प्रियस्य प्रियस्य शर्माणि शर्मण्यहिंसानस्य अहिंसानस्य सश्चिरे सश्चिर इति सश्चिरे युवाभ्याम् मित्रावरुणा मित्रावरुणोपमम् उपमम् धेयाम् उपममित्युपमम् धेयामृचा ऋचेत्ऋचा यद्धा हक्षये क्षये मघोनाम् मघोनाम् स्तोतॄणाम् स्तोतॄणाम् च स्फूर्ध्वसे स्फूर्ध्वस इति स्फूर्ध्वसे आनाः नो मित्र मित्रसुदीतिभिः सुदीतिभिर्वरुणः सुदीतिभिरिति सुदीतिभिः वरुणश्च च सधस्थे सधस्थ सधस्थ इति तधस्थे एत्या स्वे क्षये क्षये मघोनाम् मघोनाम् सखीनाम् सखीनाम् च वृधसे वृधत इति वृधसे युवन्नाः नो येषु येषु वरुणा वरुणक्षत्रम् क्षत्रम् बृहत् बृहच्च बिभृतः बिभृत इति बिभृतः गुरुनाः नो वाजः सातये वाजः सातये कृतम् वाजः सातय इति वाजः सातये कृतम् राजे राजे स्वस्तये स्वस्तज इति स्वस्तये उच्छन्त्याम् मे यजता यजता देवक्षत्रे देवक्षत्रे ऋषत्कवि देवक्षत्र इति देवक्षत्रे ऋषद्गवीति ऋषाद्गवी सुतम् सोमम् सोमन्न न हस्तिभिः हस्तिभिरापद्भिः हस्तिभिरिति हस्तिभिः आपद्भिः पद्भिर्धा आपदम् पद्भिरिति पद्भिः धावतम् नरा बिभ्रातौ बिभ्रातावच्चरानहसम् अर्चनानासमित्यर्चनानहसम् यश्चिकेत चिकेतसः स
सुक्रतुः सुक्रतुर्देवत्रा सुक्रतुरिति सुक्रतुः देवत्रासः देवत्रेति देवत्रा सब्रवीतु ब्रवीतु नः नजति नः वरुणो यस्य दर्शतः दर्शतो मित्रः मित्रो वा वनहते वनाते गिराः गिर इति गिराः ताहि श्रेष्ठा वर्चसा राजा आना श्रेष्ठ वर्चसे श्रेष्ठ वर्चसा राजा आना दीर्घश्रुतहमा दीर्घश्रुतमेति दीर्घश्रुतहमा ता सत्पाति सत्पातिरता वृथा सत्पाति सत्पाति तथा वृथा ऋतावाना ततवृथे त्रिता वृथा ऋतावाना जने जने ततवाने त्रितावाना जने जन इति जने जने यानः यानो वासे अवासे पूर्वौ पूर्वा उपब्रुवे ब्रुवे सचा सचेति सचा स्वश्व आसस्सु स्वश्व आसजते सो अश्व आसः सुचेतुना चेतुना वाजाहदे वाजां प्रदापने दापन इति दापने मित्रो अम्होः अम्होश्चेत् शीदात् आदुरो उरुक्षया आय गातुं वहनते वनत इति वनते मित्रस्य हि प्रतोर्वातः प्रतोर्वहतः सुमतिः प्रतोर्वात इति प्रतोर्वातः सुमतिरस्ति सुमतिरिति सुमतिः अस्ति विधतः विधत इति विधतः वजं मित्रस्यावासि अवासि श्यामा सप्रथस्तमे सप्रथस्तमचिति सप्रथः तमे अनेह सस्तोतायः तोतायः सत्रा तोताय इति त्वा ऊतयः सत्रा वरुणशेषसः वरुणशेषस इति वरुणशेषतः इमं मित्रा मित्रेमम् जनं यथाथः यथाथः सञ्च च नयतः नयथ इति नयतः मा मघोनः परिख्यतम् ख्यतं मो अस्माकं मो इति मो अस्माकमृषीणां गोपीठे नाः गोपीठ इति गोपीठे न वरुष्यतमित्युरुष्यतम् चिकितान सुक्रतो इति सुक्रतो देवो मत्तरिषादास ऋषादसेति ऋषादास वरुणाय ऋतपे एषसे दधीता ऋतपे एषसगित्युतपे एषसे दधीत प्रजासे महे मह इति महे ताहि क्षत्रमभिहृतम् सम्यक् अभिहृतमित्यभिहृतम् सम्यगासुर्यम् असुर्या अमाशाते आशाते इत्याशाते अथ व्रतेव मानुषम् व्रतेवेरिव्रता इव मानुषम् स्वाहा नधायि धायि दर्शतमिति दर्शतम् वामेशे येषे रथानामुर्वीम् गव्योतिमेषाम् येषामित्येषाम् रातः उव्यस्य सुष्ठुरिम् रातः उव्यस्येति राताः उव्यस्य सुष्ठुरिम् दर्हग सुष्ठुरिमिति सुष्ठुरिम् दर्हक् स्तोमैर्मनामहे मनामः इति मनामहे अधाहि हि काव्या युवम् दक्षस्य पूर्भिरद्भुता भूर्भिः अद्भुतेत्यद्भुता निकेतुना जनानाम् चिकेथे भूतदक्षसा चिकेथे इति चिकेथे भूतदक्षसेति भूतदक्षसा तदृतम् पृथिवी बृहत्श्रावजेशे श्रवजेश ऋषीणाम् श्रवजेश इति श्रवः येषे ऋषीणामित्रषीणाम् त्रयसानावरम् पृथ्वति अधिक्षरन्ति क्षरन्ति
यामाभिरिति यामभिः आयद् यद्वा वामीयचक्षसा ईयचक्षसा मित्रा ईयचक्षसेति ईयचक्षसा मित्रा वयम् वयम् च सूरजाः सूरज इति सूरजाः व्यजिष्ठे बहुपाय्ये बहुपाय्ये यते महि बहुपाय्य इति बहुपाय्ये यते महि स्वराज्ये स्वराज्य इति स्वराज्ये बलित्था इत्था देवनिष्कृतम् निष्कृतमादित्या निष्कृतमिति निःकृतम् आदित्याय दत्तम् यदतम् बृहत् बृहदिति बृहत् वरुणमित्र मित्रार्यामन् अर्यामन् वरिष्ठम् वरिष्ठम् क्षत्रम् क्षत्रमाशाथे आशाथे इत्याशाथे आयत् यद्योनिम् योनिम् हिरण्यजम् हिरण्यजम् वरुणमित्र मित्रसदाथः सदाथ इति सदाथः धर्ताराजर्षणीनाम् चर्षणीना यन्तम् सुम्नम् रिहितादसा ऋषादसेति ऋषादसा विश्वे हि विश्ववेदसः विश्ववेदसो वरुणः विश्ववेदस इति विश्ववेदसः वरुणो मित्रो अर्यवा प्रतापदेव पदेव सश्चिरे पदेवेति पदा इव सश्चिरे पान्ति पान्तिमर्त्यम् ऋषः ऋष इति ऋषः ते हि सत्याः सत्या ऋतस्पृशाः ऋतस्पृशा ऋतावानः ऋतस्पृशयितस्पृशाः ऋतावानो जने ऋतवानयितृतावानः जने जने सुनीथारः सुदानावः सुनीथासयति सुनीथासाः सुदानावोऽम्भोः सुदानावयति सुदानवः अम्भोश्चित् चतुर्चक्रायः गुरुचक्राययत्योरुचक्रायः को नु वामित्रा मित्रास्तूतः अस्तूतो वरुणः वरुणो वा तनूनामिति तनूनाम् तत्सु वामेशाते येषाते ईशते मतिः मतिरत्रिभ्यः अत्रिभ्य एषाते अत्रिभ्य इत्यत्रिभ्यः येषाते ईशते मतिः मतिरिति मतिः प्रवाह वो मित्राय गायत वरुणाय विपा गिरेति गिरा महिक्षत्रावृतम् महिक्षत्रापिति महिक्षत्रौ ऋतम् बृहदिति बृहत् सम्राजेति सम्राजाः या घृतयो ओह्नि मित्रः घृतयो ओह्नि इति घृतयो ओह्नि मित्रश्च शोभा उभा वरुणश्च चेतिः च देवेषु प्रशस्तेति प्रशस्ता तानाः नः शक्तम् पार्थिवस्य महो राजः राजो दिव्यस्येति दिव्यस्य महीवाम् क्षत्रम् देवेष्विति देवेषु ऋतमृतेन सपन्ते शिरम् दक्षमाशाते आशाते इत्याशाते अद्रुह देवो वर्धेते इति वर्धेते वृष्टिद्या रीत्या वृष्टिद्यापेति वृष्टिद्या रीत्या आपेशः रीत्या आपेति रीति इषस्पति दानुमत्याः पति इति पति दानुमत्या इति दानुमत्याः बृहन्तम् गर्तमाशाते आशाते इत्याशाते त्रिरोचना वरुणत्रीङ्घृता उतद्योन् त्रीणि मित्रधारजतः धारयथो रजांसि वावृधानापमतिम् ववृधानौ अमतिम् क्षत्रियस्यानो अनुव्रतम् रक्षामानौ रक्षामानावजुर्यम् अजुर्यमित्याजुर्यम्
इरापतिर्वरुण इरापतिर्दीरापतिः वरुणधेनवाः धेनवो वाम् वाम् मधुमत् मधुमद्वाम् मधुमतिति मधुमत् वाम् सिन्धावः सिन्धावो मित्र मित्रदुह्रे दुह्र इति दुह्रे रजस्तस्थुः तस्थुरवृषभासाः वृषभासस्तिसॄणाम् तिसॄणाम् धिषणानाम् धिषणानाम् रेतोधाः रेतोधावि रेतोधा इति रेतः धाः विद्युमन्ताः द्युमन्तजद्युमन्ताः प्रातद्देवीम् देवीमदिहितिम् अदिहितिम् जोहवीमि जोहवीमि मध्यन्दिने मध्यन्दिन उदिता उदिता सूर्यस्य उदिते द्युदीता सूर्यस्य दिसूर्यस्य राजे मित्रावरुणा मित्रावरुणा सर्वता आता सर्वता तेले सर्वता तेति सर्वता आता ईले तोकाय तोकाय तनः जायशम् संयोः योरिति योः या धर्तारा धर्तारा रजासः रजासो रोचनस्य रोचनस्योता उतादित्या आदित्या दिव्या दिव्या पार्थिवस्य पार्थिवस्य दिपार्थिवस्य वाम् देवाः देवा अमृताः अमृता आमिहिनन्ति आमिहिनन्ति मिनन्ति व्रतानि व्रतानि मित्रावरुणा मित्रावरुणा ध्रुवाणि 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 पुरूरुणा आचित् पुरूरुणेति पुरुरुणा सिद्धे यस्ति अस्त्यवाः अवो नूनम् नूनम् वाम् वरुण वरुणेति वरुण मित्रवंसि वंसि वाम् सुमतिम् सुमतिमिति सुमतिम् ता वाम् सम्यक् सम्यगद्रुह्वाना अद्रुह्वानेशम् इषामश्याम अश्याम धायासे धायास इति धायासे वयन्ते ते रुद्रा रुद्रा स्याम स्यामेति स्याम पातन्नाः नो रुद्रा रुद्रा वायुभिः वायुभिरुत वायुभिरिति वायुभिः उदत्रा आजेथाम् त्राजेथाम् सुत्रात्रा सुत्रात्रेति सुत्रात्रा तुर्यामदस्योन् दस्योन् तनोभिः तनोभिरिति तनोभिः मा कस्य अद्भुतक्रतो अद्भुतक्रतो यक्षम् अद्भुतक्रतो इत्यद्भुतक्रतो यक्षम् भुजेमा तनोभिः तनोभिरिति तनोभिः मा शेषसा मा तनसा तनसेति तनसा आनाः नो गन्तम् गन्तम् ऋषादसा वरुण मित्रा बर्हणा बर्हनेति बर्हणा उपेमम् इमम् चारुमध्वरम् अध्वरमित्यध्वरम् विश्वस्य हि प्रचेतसा वरुण प्रचेतसेति प्रचेतसा वरुण मित्रराजाथः राजाथ इति राजाथः ईशाना पिप्यतम् धिजाः धिज इति धिजाः उपानः नः सुतमागातम् गतम् वरुण मित्रा दाशुषाः दाशुर इति दाशुषाः अस्य सोमस्य भीतये मित्रे वरुणे वयम् गेर्भिर्जुहुमः गेर्भिरिति गेहिभिः जुहुमो अत्रिवदित्यत्रिवद् निबर्हिषि सततम् सोमः पीतये इति सोमः पीतये व्रतेन स्थो ध्रुवक्षेमा धर्माणा ध्रुवक्षेमेति ध्रुवक्षेमा धर्माणा यातजज्जनेति जातजट निबर्हिषि सततम् सोमः पीतये मित्रश्च च नः नो वरुणश्च जुषेता यज्ञमिष्टजे इष्टज इति इष्टजे निबर्हिषि सतताम् सोमः पीतये इति सोमः पीतये यदद्यस्थः पारावति परावतीति परावति यदर्वावति अर्वावत्यश्विना अश्विनेत्यश्विना यद्वा पुरुभुजा
पुरुभुजेति पुरुभुज यदन्तरिक्षे अन्तरिक्ष आगतम् आगतम् कटपितिः कटम् इहत्या या पुरुभूतः मा पुरुभूता मा पुरुभूतमेति पुरुभूतः मा पुरु दंसांसि दंसांसि बिभ्राता बिभ्रतेति बिभ्राता परस्या या आमि याम्यध्रीगो अध्रीगो हुवे अध्रीगो यद्यध्रीगो हुवे तुविष्टः मा भुजे तुविस्तमेति तुविहितः मा भुज इति भुजे ईर्माण्यत् अन्यद्वपुषे वपुषे वपोः वपुश्चक्रम् चक्रम् रथस्य ये मथुः ये मथुरिति ये मथुः पर्यन्या अन्या नाहूषा युगा मह्ना रजांसि दीयथ इति दीयथः तदूषो ओङ्गित्यो सुवा वामेना येना कृतम् विश्वायत् यद्वा वामनो अनुष्टवे स्तव इति स्तवे नाना जातौ जाता वा रेपसा अरेपसा समस्मे अस्मे बन्धुम् अस्मे यत्यस्मे बन्धुमे जातुः ये याथुः ईयथुरिति ईयथुः आयत् यद्वा वां सूर्या रथम् तिष्ठद्रघुष्यतम् सदा रघुष्यतमिति रघुष्यतम् सदेति सदा परिवा वामरुषाः अरुषावयाः वयो घृणा वहरन्ते वरन्त आतपाः आतपजित्यातपाः युवोरत्रीः अत्रिश्चिकेतते नरा सुम्नेन चेतसेति चेतसा घर्मं यद्वा वामरेपसम् नासत्यास्ना आस्ना भुरञ्जते उग्रो वां ककुहो यजिः शृण्वे यामे एषु सन्तनिरिति सन्तनिः यद्वा वां दंसोभिरश्विनाभिरिति दंसाभिः अश्विनात्रेः अत्र नरावर्तहते मध्वा ऊषो ॐगित्यो सुमधूयुवा मधुयुवा रुद्रा मधुयुवेति मधुयुवा रुद्रा सिशक्ति पिप्युषी सिशक्ति पिप्युषीति यत्समुद्रा समुद्रादि अतिपर्षातः पक्वाः पृक्षो भरन्त वामिति वां सत्यमित् यद्वै वा ओ अश्विना ओङ्गित्यो अश्विना युवा मा आहुः आहुर्मयो भुवेति मयः भुवा यामहूतः मा यामहूतमेति यामहूतः मा यामन्ना मृळयत्तः मा मृळयत्तमेति मृळयत्तः मा इमा ब्रह्माणि वर्धानाश्विभ्याम् सन्तु अश्विभ्यामित्यश्वेभ्याम् सन्तु शन्तः मा शन्तमेति शान्तः मा या रक्षा रथाङ्गिवा वो ओचाम रथानिवेति रथार इव अवो ओचाम बृहन्नमः नम इति नमः कूष्ठो देवो गोस्थ इति गोस्थाः देवावश्विनाः अश्विनाद्या दिवः दिवो मनावसो इति मनावसो तच्छ्रावतः श्रवथो वृषन्वसो अत्रेः वृषन्वसो इति वृषन्वसो अत्र वामाविवासते विवासतेति विवासते कुहत्या या कुह नो श्रुता दिवि देवा नासत्येति नासत्या कस्मिन्नायाततः यतथो जने कः को वां नदीनां
सचेति सचा कय्याथः याथः कम् अगच्छतः गच्छतः कमच्छा अच्छा युञ्जाथे युञ्जाथे रथम् युञ्जाथे इति युञ्जाथे रथमिति रथम् कस्य ब्रह्माणि रन्यथः रन्यथो वयम् वामुष्मसि उष्मसीष्टजे इष्टज इति इष्टजे पौरम् चेद्धे उदप्रदम् उदप्रदमित्युदप्रदम् पौराय चिन्वाथः जिन्वाथ इति जिन्वाथः यदि गृभीतता आदये सिंहमिव आदय इति गृहीता आदय सिंहमेव द्रुहः सिंहमिवेति सिंहम् इव द्रुहस्पदे पद इति पदे प्रत्यवानाद्युदुर्षाः युदुर्षो वव्रिमत्कम् अत्कन्न न मुञ्चतः मुञ्चथ इति मुञ्चतः युवायते यदि कृतः पुनराकामम् आकामम् कामः मृण्वे बद्धाः अयते बद्धाः अस्थिः इवा वामिह यः स्तोता स्मसि वां सन्दृशे सन्दृशेति सन्दृशे सृज इति सृजे नो श्रुतम् मे आगहतम् कथमवोभिः अवोभिर्वादिनीवसो अवोभिरित्यवाहभिः वादिनीवसो इति वादिनीवसो ओ वामद्य अद्य पुरूणामावौह्ने वौह्ने मर्त्यानामिति मर्त्यानाम् ओ विप्राः विप्रो विप्रवाहसा कः विप्रवाहसेति विप्रवाहसा ओ यज्ञैर्वादिनीवसो इति वादिनीवसो वां रथो रथानाम् येष्ठो यात्वश्विना अश्विनेत्यश्विना पुरोचित चिदस्मजः अस्मजस्थिरः अस्मयुरित्यस्मायुः स्थिर आङ्गूषः आङ्गूषो मर्त्येष्वा येत्या शमूषो ऊहुङ्गित्यो सुवा वां मधुयुवास्माकम् मधुयुवेतिः मधुयुवा अस्माकमस्तु अस्तु चर्कृतिरिति चर्कृतिः अर्वाचीनाभिः चेतसा विचेतसा विचेतसेति विचेतसा विभिष्येनेव विभिरिति विभिः श्येनेव दीयतम् श्येनेवेति श्येना इव दीयतमिति दीयतम् अश्विनायत् यद्ध हकर्हि चिच्छुश्रूजातम् शुश्रूजातमिमम् शुश्रुजातमिति शुश्रुजातम् इमम् हवमिति हवम् वस्वीरुषो ओङ्गित्यो सुवा वाम्भुजः भुजः पृञ्चन्ति सुवा वां पृचाः पृच इति पृचाः प्रियतामम् रथम् प्रियताममिति प्रियातहमम् रथम् वृषाणम् वसुवाहनमिति वसुवाहनम् स्तोता वामश्विनौ अश्विना वृषेः स्तोमेन प्रति भूषति माध्वी मम माध्वी इति माध्वी मम श्रुतम् हवमिति हवम् अत्यायातमश्विना आतमित्याधि आयातम् अश्विना तिरो विश्वा अहम् सनेति सना दस्रा हिरण्यवर्तने सुषुम्ना हिरण्यवर्तने इति हिरण्यवर्तने सुषुम्ना सिन्धुवाहसा सुषुम्नेति सुषुम्ना सिन्धुवाहसा माध्वी सिन्धुवाहसेति सिन्धुवाहसा माध्वी मम श्रुतम् हवम् आनाः नो रत्नानि बिभ्रातावश्वीना गच्छातम् युवमिति युवम् रुद्रा हिरण्यवर्तने जुषाना
हिरण्यवर्तने इति हिरण्यवर्तने ईशाना वाजिनीवसो वाजिनीवसो माध्वीः वाजिनीवसो इति वाजिनीवसो माध्येमवश्रुतं हवम् सुष्टुभो वां सुस्तुभ इति सुस्तुभाः वां वृषन्वसो वृषन्वसो रथे वृषन्वसो इति वृषन्वसो रथे वानीची वानीच्याहिता आहितेत्याहिता उत वां ककुहः ककुहो मृगः मृगः पृक्षाः पृक्षः कृणोति कृणोति वापुषः वापुषो माध्वीः माध्येमवश्रुतं हवम् बोधित्मानता रथ्या बोधित्मानसेति बोधितमानता रथ्ये शिरा इशिराः हवनश्रुता हवनश्रुतेति हवनश्रुता विभश्यवाणम् वेभिरिति वेभिः च्यवातमश्विना अश्विनानि निजाथः याथो अद्वाजाविनम् अद्वाजाविनम् माध्वीः माध्येमवश्रुतं हवम् वान्नरा नरा मनोयुधाः मनोयुधोऽश्वासः मनोयुधजिते मनः युधाः अश्वासः पृषितप्सावः पृषितप्सावजिते पृषिताप्सावः भजो वहन्तु वहन्तु पीतजे पीतजे सह सह सुम्नेभिः सुम्नेभिरश्विना अश्विना माध्वीः माध्येमवश्रुतं हवम् अश्विनावेह येह इह गच्छतम् गच्छतम् नासत्या नासत्या मा विवेणतम् वेणतमिति वेणतम् तिरश्चित् चिदर्यया अर्यया परि अर्ययेत्यर्यया परिवर्तिः वर्तिर्यातम् यातमदाभ्या अराभ्या माध्वीः माध्येमवश्रुतं हवम् अस्मिन् यज्ञे यज्ञे अदाभ्या अदाभ्या जरितारम् जरितारम् शुभः शुभस्पतिः पते इति पते अवश्यमश्विना अश्विना युगम् युगम् गृणन्तम् उपाभूषतः भूषतो माध्वीः माध्येमवश्रुतं हवम् अभोदुषाः उषा ऋषत्पशुः ऋषत्पशुराग्निः ऋषत्पशुरितिरुषात् पशुः आग्निः अग्निराधायि अधायि ऋत्विजाः ऋत्वयजित् अयो ओजिवा वां वृषन्वसो वृषन्वसो रथाः वृषन्वसो इति वृषन्वसो रथो ओदस्रो दस्रावमर्त्यः अमर्त्यो माध्वीः माध्येमवश्रुतं हवम् आभाति भात्यग्निः अग्निरुषसा उषसामनेकम् अनेकमुद् विप्राणाम् देवजाः देवजा वाचाः देवजा इति देवजाः वाचो अस्तुः अस्तुरित्यस्तुः अर्वाञ्च नूनम् रथ्या रथ्येह इह यातम् पीपिवांसमश्विना पीपिवांसमिति पीपिवांसम् अश्विना घर्ममच्छ अच्छेत्यच्छ न संस्कृतम् प्रमीमीतः मीतो कमिष्ठान्ति नूनमश्विना अश्विनो वस्तुतेह वस्तुतेत्युपस्तुता इहेतीह दिवा अभिवित्ते अभिवित्वयत्याभिवित्ते अवसागामिष्ठा आगामिष्ठा प्रदे आगामिष्टेत्यागामिष्ठा प्रत्यवर्तिम् दाशुषे टम्भाविष्ठा शम्भाविष्ठेति शाम्भाविष्ठा आया आदम् यातम् सङ्गवे प्रातः सङ्गवजति सङ्गवे प्रातरह्नाः अह्नो मध्यन्दीन उदिता सूर्यस्य उदितेत्युत इहिता सूर्यस्य नक्तमवासा अवासा शन्तामेनेति शान्तामेन इदानीम् पीतिरश्विना दहतान तदानेति इदम् हि वाम् पृथिवी स्थानमोकाः ओका इमे गृहा अश्विनेदम् इदम्
दुरोनमिति दुरोनम् आनो दिवो बृहदः पर्वतादाद्भ्यो यातम् अद्भयज्जतभ्यः यातमिषम् इषमोर्जम् ऊर्जम् वहन्ता वहन्तेति वहन्ता समश्विनो रवासा नूतनेन मयो भुवा सुप्रणीति गमेम आनो रयिम् वहतमोदवीराणा विश्वा अन्यमृता सौभागानि प्रातर्यावाना प्रथमा प्रातर्यावानेति प्रातः यावाना प्रथमा यदध्वम् यदध्वम् पुरा गृध्रादरहर्षः अरहर्षः पिबातः पिबात इति पिबातः प्रातर्हि हि यज्ञमश्विना अश्विना दधाते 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 इति दधाते शंसन्ति कवयाः पूर्वभाजाः पूर्वभाजयते पूर्वभाजाः प्रातर्यजध्वम् यदध्वमश्विना हिनोत न सायमस्ति देवया अदुष्टम् देवया इति देवयाः अदुष्टमित्यदुष्टम् उतान्यः अन्यो अस्मद्यजते यजते चावाः आवः पूर्वः पूर्वो यजमानः पूर्व इति पूर्वः यजामानोपनीयाने वनीयानिति वनीयान् हिरण्यत्वम् मधुवर्णः हिरण्यत्वगिति हिरण्यत्वग् मधुवर्णो घृतस्नोः मधुवर्ण इति मधुवर्णः घृतस्नुः पृक्षाः घृतस्नुरिति घृतस्नुः पृक्षो वहन्नारथाः आरथाः रथो वर्तते वापिति वाम् मनोजवा अश्विना मनोजवा इति मनाः जवाः अश्विना वातारम्भाः वातारम्भा इति वातारम्भाः येन आतिजातः अतिजाथो दुरितानि अतिजाथ इत्यातिजातः दुरितानि विश्वा दुरितानीति दुहितानि विश्वेति विश्वा यो भूयिष्ठम् नासत्याभ्याम् विवेश तरिष्ठम् विद्वो ररहते विभागयते विभागे तोकमस्य अस्य पीपरच्छमीभिः शमेभिरनो ऊर्ध्वभासः अनो ऊर्ध्वभासः सदम् अनो ऊर्ध्वभास इत्यनो ऊर्ध्वभासः सदमित् तुतुर्यादिति तुतुर्यात् समश्विनो रवासा नूतनेन मयो भुवा सुप्रणीति गमेम आनो ओरजिम् वाहतमोदवीराणा विश्वा अन्यमृता सौभागानि अश्विनावेह गच्छतन्नासत्यामा विवेणदम् हंसाविव पततम् हंसा विवेति हंसौ इव पततपासुतान् आसुतान् सुतान् उपेत्युप अश्विना हरिणाविव गौराविव हरिणा विवेति हरिणो इव गौराविवानो गौराविवेति गौरौ इव यवासमिति यवासम् हंसाविव पततमासुताम् उप अश्विना वादिनीवसो जुषेथाम् वादिनीवसो इति वादिनीवसो जुषेथा यज्ञमिष्टजे इष्टज इति इष्टजे हंसाविव पततमासुताम् उप आत्रिर्यत् वामवरोहन् रवीसम् अवरोहन्नित्यावरोहन् रवीसमजो नाधमानेव योषा नाधमानेवेति नाधमाना इव योषेति योषा शेनस्य चिज्जवासा अगच्छतमश्विना शन्तमेनेति शान्तमेन जिहीष्व वनस्पते योनिः शोष्यन्त्या इवेति शोष्यन्त्याः इव श्रुतम् मे अश्विना हवम् सप्तबद्धिम् च सप्तबद्धिमिति सप्तबद्धिम् च मुञ्चतमिति मुञ्चतम्
भीताय नाधमानाय नाधमानाय ऋषाये ऋषाये सप्तबद्धये सप्तबद्धय इति सप्तबद्धये मायाभिरश्विना अश्विना युवं वृक्षं वृक्षं संच चापि विच चाचतः अचत इत्याचतः यथा वादाः वादः पुष्करणीं समिङ्गजाति सर्वताः समिङ्गजतीति समिङ्गजाति सर्वत इति सर्वताः एवाते ते गर्भाः गर्भा एजतो निरयितो दशमास्यः निरयित्विति निरयितो दशमास्य इति दशमास्यः यथा वाताः वातो यथा वनं यथा समुद्रः समुद्र ये जाति एवा त्वं दशमास्य सह दशमास्येति दशमास्य सह वा अवेहि जराजुनेति जराजुहुना दशमासान् शशयानः कुमारो अधि मातरीति मातरी निरयितो जीवः निरयित्विति निरयितो जीवो अक्षादो जीवः जीवो जीवन्त्या अधित्यधि महेनाः अद्य बोधयोषाः उषो राजे दिवित्महति यथा आचित् छिन्नः अबोधयः सत्यश्रावसि वाये सत्यश्रावसेति सत्यश्रावसि वाये सुदाते अश्वासोनृते सुदात इति सुदाते अश्वासोनृत इत्यश्वासोनृते यासु सुनीथे शौचद्रथे सुनीथयते सुनीथे शौचद्रथयते शौचद्रथे यौच्छाः औच्छो दुहितः दिवयते दिवः सावि सहि एतत् सत्यश्रावति बाह्ये सुदाते अश्वासोनृते सानाः नो अद्याभरद्वासुः आभरद्वासुर्वि आभरद्वासुरित्या आभरद्वासुः उच्छादुहितः दुहितर्दिवः दिवयते दिवः यो इति योच्छाः औच्छसहि एयसि सत्यश्रावसि वाये सुदाते अश्वासोनृते अभिये ये त्वा विभावरे स्तोमैः विभावरेति विभावरे स्तोमैर्गृह्णन्ति वह्नाज इति वह्नाजः मघैर्माघोनि सुश्रियाः सुश्रियो दामन्वन्तः सुश्रिय इति सुश्रियाः दामन्वन्तः सुरादयाः दामन्वन्त इति दामन्वन्तः सुरादयः सुरादय इति सुरादयाः सुराते अश्वासोनृते यच्चिद्धिरे गणा इमे छदयन्ति मघत्ताज इति मघत्ताजे परीचित् चिद्वष्टायः वष्टायो दधुर्ददातः ददातो राधाः राधो अह्रायम् सुजाते अश्वासोनृते ऐषु येषु धा वीरवत्यशाः वीरवदते वीरवहत् यश उषाः उषो मघोनि सूरिष्विति सूरिषो येनाः नो राधांसि अह्राया मघवानः मघवानो अरासत मघवानगिति मघवानः अरासत सुदाते अश्वासोनृते तेभ्यो द्युम्नं बृहद्यशाः यश उषाः उषो मघोन्यावाः आवाह वहे देवः येनो राधांस्यश्व्या गव्या भजन्त सूरजः सुदाते अश्वासोनृते उतनाः नो गोमातीरिषाः गोमातीरिति गोमातीः इष आवाह दुहितर्दिवः दिवयते दिवः
साकं सूर्यस्य रश्मिभिः शुक्रैः रश्मिभिर्दे रश्मिभिः शुक्रैः शोचद्भिरर्चिभिः शोचद्भिर्दिशोचर्भिः अर्चिभिः सुराते अर्चिभिरित्यर्चिभिः सुराते अश्वादोनते युच्छा उच्छादुहितः दुहितर्दिवः दिवो मा चिरन्तानुथाः तनुथा अपाः अप इत्यपाः नेर यित्वा त्वास्तेनं यथा रिपुं तपाति सूराः सूरो अर्चिषा सुजाते अश्वदोनते एतावद्वा वेर इदोषः उषस्त्वं तं भूयो वा दातुमर्हसि अर्हसीत्यर्हसि या स्तोत्रभ्यो विभावरि स्तोत्रभ्ययते स्तोत्रभ्यः विभावर्युच्छन्ति विभावरेति विभावरि उच्छन्ति न प्रमीयासे सुदाते प्रमीयासगिति प्रमीयासे सुदाते अश्वः सोदते जुदद्यामानं बृहतीम् जुतद्यामानमिति जुतद्यामानं बृहते मृतेन ऋतावारीमरुणप्सुम् ऋतवारीमित्रतावारीम् अरुणप्सुम् विभातीम् अरुणप्सुमित्यरुणप्सुम् विभातीमिति विभातीम् देवीमुषसम् स्वारावहन्तीम् प्रति आवहन्तीमित्यावहन्तीम् विप्रासो मतिभिर्जरन्ते मतिभिरते मतिभिः जरन्त गिरे जरन्ते येषा जनं दर्शता बोधयन्ति सुगान् पतः सुगानिति सुगान् पथः कृण्वते यात्यग्रे अग्र इत्यग्रे बृहद्रथा बृहद्रथेति बृहद्रथा बृहदे विश्वमिन्वोषाः विश्वमिन्वेति विश्वम् इन्वा उषा ज्योतिर्यच्छति यच्छत्यग्रे अग्रे अह्नामित्यह्ना एषा गोभिररुणेभिः अश्रे एधन्ति रजिमप्रायुचक्रे अप्रायुविद्यप्रायो चक्र इति चक्रे पथो रदन्ते सुविताय देवी पुरुष्टुता विश्ववारा पुरुष्टुतेति पुरुष्टुता विश्ववारावि विश्ववारेति विश्ववारा भातीति भाति येषा व्येनि भवति व्येनीति भवति द्विबर्ह आविष्कृण्वाना द्विबर्हाजद्विबर्ह आविष्कृण्वाना तन्वम् आविष्कृण्वानेत्य आविष्कृण्वाना तन्वम् पुरस्तादति पुरस्ताद् उदस्य बन्धा मन्वेति साधु प्राजानति वनदिशो मिनाति येषा शुभ्रा न तन्वाः तन्वो विदानोर्ध्वेव स्नाति ऊर्ध्वेवेत्योद्ध्वा इव स्नाति दृशये नः अस्तादित्यस्ताद् अपद्वेषाः द्वेषो बाधामाना तमांस्युषाः उषा दिवो दुहिता ज्योतिषागात् अगादित्यागात् येषा प्रतीची दुहिता दिवो नृन् योषे एव भद्रा योषेवेति योषा इव भद्राणि ऋणीते अप्साः अप्सयत्यप्साः व्योर्मति दाशुषे व्योर्मतीति विपूर्मति दाशुषे वार्याणि पुनः ज्योतिर्युवतिः पूर्वथा कः पूर्वथेति पूर्वथा अकरित्याकः
युञ्जते मनाः मन उत युञ्जते युञ्जते धियाः धियो विप्राः विप्रा विप्रस्य बृहतः बृहतो विपश्चिताः विपश्चितजते विपश्चिताः विहोत्राः होत्राः दधे वजुनावित् वजुनाविदेकाः वजुनविदिते वजुनावित् एक इत् इन्महि महि देवस्य सवितुः परिष्टुतिः परिस्तुतिरिति परिस्तुतिः विश्वा रूपाणि प्रति मुञ्चते कविः प्रासावीत् असावीत् भद्रम् द्विपदे चतुष्पदे द्विपदजते द्विपदे चतुःपदजते चतुःपदे विनाकम् नाकमक्षत् सविता वरेण्यो नो प्रजानामुषसाः प्रजानमिति प्रजानम् उषसो विराजति राजतीति राजति यस्य प्रजानमनो प्रजानमिति प्रजानम् अन्वन्ये अन्य इद्ययुः ययुर्देवाः देवस्य महिमानमोजसा ओजसेत्योजसा यः पार्थिवानि विममे सः विमम इति विममे स एताशो रजांसि देवः सविता महित्वनेति महित्वना उत यासि सवितस्त्रीणि सवितरिति सवितः त्रीणि रोचनोत उत सूर्यस्य रश्मिभिः स्वम् रश्मिभिरिति रश्मिभिः उच्यसेत्युच्यसि उत रात्रीम् उभयतः परीयसे ईयस उत मित्रो भवसि देवधर्माभिरिति धर्मभिः उतेशीषे ईशिते प्रथवस्य त्वम् प्रथवस्येति प्रथवस्य त्वमेकाः एक इदुत पूषा भवसि देवयामाभिरिति यामभिः उतेदम् इदम् विश्वम् भुवानम् विराजसि राजसि श्यावाश्वस्ते श्यावाश्वजति श्यावा अश्वः ते सवितस्तोमम् सवितरति सवितः स्तोमामानशे आनशयत्या आनशे तत्सावितुः सवितर्वृणीमहे वयम् देवस्य भोजानमिति भोजातम् श्रेष्ठम् सर्वधातामन्तुरम् सर्वधातापमिति सर्वधातहमम् तुरम् भगस्य धीमहि आस्य हि स्वजः शस्तरम् सवितुः स्वजारस्तरमिति स्वजाशहतनम् सवितुः कच्छन प्रियमिति प्रियम् न मिनन्ति स्वराज्यमिति स्वराज्यम् स हि रत्नानि दाशुषे सुवाति सविता भगयति भगाः तम् भागम् चित्रमीमहे इति ईमहे अद्यानाः नो देवसवितः प्रजावहत् सवितरति सवितः प्रजावत्सावीः प्रजावहत् सावीः सौभागमिति सौभागम् परा दुष्वप्न्यम् दुःस्वप्न्यमिति दुःस्वप्न्यम् सुवेतिः सुवा विश्वानि देवसवितः सवितर्दुरितानि दुरितानीति दुहितानि परा सुवेतिः तुवा यद्भद्रम् तत् तन्नाः न आसुव सुवेतिः तुवा अनागसो अदीतय देवस्य सवितुः सवयते सवे विश्वा वामानि धीमहि विश्वरे एवं सत्वादिम् विश्वरे एवमिति विश्वादे एवम्
सत्पादिं सूक्तैः सत्पादिमिति सत्पादिं सूक्तैरद्य सूक्तैरते सूक्तैः अद्या वृणीमहे वृणीमहे सत्यसावं सवितारं सत्यसावमिति सत्यासहवं सवितारमिति सवितारं ययिमे इमे उभे इमे इति इमे उभे अहानि उभे इत्युभे अहानि पुरः अहानि इत्यहानि पुरयेति येत्यप्रायुच्छन् अप्रायुच्छन्नित्यप्रायुच्छन् स्वाधीर्देवः स्वाधीर्ते सुखाधीः देवः सविता सवितेति सविता यजिमा इमा विश्वा विश्वा जातानि जातान्य आश्रावयति आश्रावयति श्लोकेन आश्रवयतीत्य आश्रवयति श्लोकेनेति श्लोकेन प्रच च सुवाति सुवाति सविता सवितेति सविता अच्छा वद वद तवसं तवसं गीर्भिः गीर्भिराभिः गीर्भिर्दे गेभिः आभिस्तुहि स्तुहि पर्जन्यं पर्जन्यं नमहसा नमदाभिवासा आविवासा विवासेति विवास कणिकृतवृषभः वृषभो जीरदा आनुः जीरदा आनुरेताः जीरदा आनुरिति जीरदा आनुः रेतो दधाति दधात्योषाधीषु ओषाधीषु गर्भम् गर्भमिति गर्भम् विवृक्षान् वृक्षान् हन्ति हन्त्युत उत हन्ति हन्ति रक्षसाः रक्षसो विश्वम् विश्वम् विभाज विभाज भुवानं भुवानं महाबाधात् महाबाधादिति महाबाधात् उदाना आगाः आगा ईशते ईशते वृष्ट्यापतः वृष्ट्यापतो यत् वृष्ट्यापत इति वृष्ट्यापतः यत्पर्जन्याः पर्जन्यस्तनयन् स्तनयन् हन्ति हन्ति दुष्कृताः दुःकृत इति दुःकृताः रथेव कषाय रथेवेति रथे इव कषयाश्वान् अश्वान् अभिक्षिपन् अभिक्षिपन्नाविः अभिक्षिपन्नित्याभिक्षिपन् आविर्दूतान् दूतान् कृहृते कृते वर्ष्यान् वर्ष्याः अहेत्यः दूरात् सिंहस्य सिंहस्य स्तनथाः स्तनथा उदेहिरते ईरते यत् यत्पर्जन्याः पर्जन्यः कृणुते कृणुते वर्ष्यम् वर्ष्या अन्नभाः नभ इति नभाः प्रवाताः वाता वान्ति वान्ति पतयन्ति पतयन्ति विद्युताः विद्युत उत विद्युतजते विद्युताः उदोषाधीः ओषाधीर्जिहाते जिहाते पिन्वहते पिन्वहते स्वाहा स्वारिति स्वाहा इरा विश्वस्मै विश्वस्मै भुवहनाय भुवहनाय जायते जायते यत् यत्पर्जन्याः पर्जन्यः पृथिवीम् पृथिवीम् रेतसा रेतसा वहति अवतीत्यवहति यस्य व्रते व्रते पृथिवी पृथिवी नन्नहमीति नन्नहमीति यस्य व्रते व्रते शफवहत् शफवज्जर्भूरीति शफवदिति शफवहत् जर्भूरीति जर्भूरीति यस्य व्रते व्रत ओषाधीः ओषधीर्विश्वरूपाः विश्वरूपाः सः विश्वरूपाजिति विश्वरूपाः सनाः नः पर्जन्य पर्जन्यमहि महि शर्म शर्म यच्छ यच्छेति यच्छ दिवो नाः नो वृष्टिम् वृष्टिम् मारुतः मरुतो ररेध्वम् ररेध्वम् प्रविन्वत पिन्वत वृष्णाः वृष्णो अश्वस्य अश्वस्य धाराः धारा इति धाराः अर्वाङ्गेतेन एतेन स्तनयित्नुना स्तनयित्नुनेः एहि इह्यपः अपो निषिञ्चन् निषिञ्चन्नसूरः निषिञ्चन्निति निषिञ्चन् असूरः पिता पितानाः नजति नः अभिक्रन्द क्रन्दस्तनय स्तनयगर्भम् गर्भमाधाः आधाः धावदन्वता उदन्वता परि उदन्वतेत्युदन्वता परिदीजा दीजारथेन
रथेनेति रथेन द्रुतिंसु सुकर्ष कर्षविषीतं विषीतं यञ्चं विषेतविदवे सिहितं यञ्चं समाः समा भवन्तु उद्वताः उद्वतो निपाताः उद्वतयच्युतपताः निपाता इति निपाताः महान्तं कोशमुत् उदाच अचानि निषिञ्च सिञ्च स्यन्दन्तां कुल्या विषीताः पुरस्तात् विषेता इति विषीताः पुरस्तादिति पुरस्तात् घृतेन द्यावा पृथिवी पृथिवी इति द्यावा पृथिवी व्यन्धे उन्धितुप्रपानं सुप्रपानं भावतु सुप्रपानमिति सुप्रपानं भवत्वज्ञाभ्याः अज्ञाभ्ययत्यज्ञाभ्याः पर्जन्यकनिक्रदस्तनयन् हंसि दुष्कृताः दुःकृतजिते दुःकृताः प्रतीदम् इदं विश्वं मोदते यत्किञ्च च पृथिव्यामधीत्यधि वर्षमुत उदुषो भूङ्गित्यो सुगृभायाकाः अगर्धन्वानि धन्वान्यत्येतवै अत्येतवा इत्यदि एतवै भूङ्गित्यो अदेजन ओषाधीर्भोजहनायकम् कमुत प्रजाभ्यो विदः प्रजाभ्य इति प्रजाभ्याः अविदो मनीषापिति मनीषा बलित्था पर्वतानां खिद्रं बिभर्षि पृथिवीति पृथिवी प्रजा या भूमिं प्रवत्वति मह्ना जिनोषि महिनीति महिनी स्तोम आसस्व त्वा विचारिणि प्रति विचारिणीति विचारिणी प्रतिष्ठोभन्ति स्तोभञ्जक्तुभिः अक्तुभिरित्यक्तुभिः प्रजा या वाजन्न न हेषन्तं पेरुमस्यासि अस्यस्य अर्जुनेत्यर्जुने दृढाचित् चेत्या या वनस्पतेन् क्ष्मजा दर्धर्ष्योजसा ओजसेत्योजसा यत्ते ते अभ्रस्य विद्युताः विद्युतो दिवः विद्युदजते विद्युताः दिवो वर्षन्ति वृष्टज इति वृष्टजाः सम्राजे बृहत् सम्राजगते सम्राजे बृहदर्चा कभीरं ब्रह्म प्रियं वरुणाय श्रुतायेति श्रुताय बीजः यो जघान शमितेव चर्म शमितेवेति शमिता इव चर्मोपस्थिरे पृथिवीम् उपस्थिरयत्योपस्थिरे पृथिवीं सूर्यायेति सूर्याय वनेषु या अन्तरिक्षं ददान वाजमर्वत्सु पयाः अर्वत्स्वित्यर्वहत्सु पया उसृजास्वित्युसृजा आसो हृत्सु हृत्स्विते हृत्सु क्रतुं वरुणो अप्स्वा अग्निम् अप्स्वित्यपसु अग्निम् दिवि सूर्यमदधात् सोममद्रौ अद्राविद्यद्रौ नीचीनः वारं वरुणः नीचीनः वारमिति नीचीनः वारं वरुणः कबन्धं ससर्ज रोदासी अन्तरिक्षम् रोदासी इति रोदासी अन्तरिक्षमित्यन्तरिक्षम् तेन विश्वस्य भुवानस्य राजा यवन्न न वृष्टिर्व्योनत्ति
उनत्ति भूम भूमेति भूम उनत्ति भूमिं भूमिं पृथिवीं पृथिवीमुत उदद्यां यां यदा यदा दुग्धं दुग्धं वरुणः वरुणो वष्टि वष्ट्यात् आदित् इदिदेत् समभ्रेण अभ्रेण वसत वसत पर्वतासः पर्वतारस्तविषीयन्ताः तविषीयन्तः श्रथयन्त तविषीयन्त इति तविषीयन्ताः श्रथयन्त वीराः वीरा इति वीराः इमामूषु ओङ्गित्यो स्वा आसुरस्य आसुरस्य श्रुतस्य महीं महीं मायां मायां वरुणस्य प्रवोचम् वोचमिति वोचम् मानेनेव तस्थिवान् मानेनेवेति मानेन इव तस्थिवान् अन्तरिक्षे तस्थिवानिति तस्थिवान् अंतरिक्षे विजः यो ममे ममे पृथिवीं सूर्येण सूर्येनेति सूर्येण इमामूनो ऊङ्गित्यो नु कविताहमस्य मायां कवितामस्येति कविताहमस्य मायां महीं देवस्य नगिराराधर्ष आराधर्ष दधर्षेति दधर्ष ये कय्यत् यदुत्ना न प्रणन्त्येनीः आसिञ्चन्तीरवनाजः आसिञ्चन्तीरित्या आसिञ्चन्तीः अपनहजः समुद्रमिति समुद्रम् अर्यं यं वरुणमित्र्यं मित्यं वा सखायं वा वासदं सदमित् यद्भ्रातहरं वा वेदी वा वेषं वा नित्यं वरुणारहणं वा वायत् सीमागाः आगश्च कृमा शिश्रथाः तदिति तत् हितवासो यद्रिपुः रिपुर्न न दीवी यद्वा घ सत्यमुत यत् यन्न न विद्मेति विद्मा सर्वाता ताविश्य शिथिरेव देवा शिथिरेवेति शिथिरा इव देवाधा ते श्याम वरुणप्रयासाः प्रयास इति प्रयासाः इन्द्राग्नेयमवाथः अवाथ उभावादेषु वाजेषु मर्त्यमिति मर्त्यम् दृढाचीत् चेत्सः स भेदद्युम्ना वाणीरिव त्रिदः वाणीरिवेति वाणीः इव त्रिदः या पृतः नासो दुष्टराया दुस्तरेति दुस्तरा या वाजेषु श्रवायेति श्रवाय्या या दर्शनीरभि इन्द्राग्नि इति इन्द्राग्नि ता हवामः इति हवामहे तयोरित् अमावत्शवाः अमहवदित्यमवत् शवस्तिग्मादित्युन्मघोनोरिति मघोनोः प्रतितृणा गवां वृत्रघ्न एषः ते वृत्रघ्न इति वृत्राघ्ने एषः ते ईशत इति ईशते तावामेषे रथानामिन्द्राग्नि हवामहे इन्द्राग्ने इति इन्द्राग्ने हवामः इति हवामहे पते तुरस्य पते इति पते तुरस्य राधासो विद्वांसा गिर्वाणस्तमेति गिर्वाणः तमा वृधन्तावनो द्योन्मर्ता आय देवौ देवावतभा अरभेत्यरभा अर्हन्ताचित्
त्वित्पुरः पुरो दधे दधेंशे एव देवौ अंशे वेद्यंशा इव देवावर्वाते अर्वातयत्यर्वाते येवेन्द्राग्निभ्याम् आवि इन्द्राग्निभ्यामिति इन्द्राग्निभ्याम् आविहव्यम् हव्यम् शोष्यम् घृतम् न पूतमद्रिभिरित्यद्रिभिः सूरिषश्रवाः श्रवो बृहद्रजिम् गृणत्सु दिधृतम् गृणत्स्विति गृणत्सु दिधृतमिषम् गृणत्सु दिधृतम् गृणत्स्विति गृणत्सु दिधृतमिति दिधृतम् प्रवाह वो महे मतयाः मतयो यन्तु विष्णावे मरुत्वाते गिरिजाये भजामहरुत् गिरिजा इति गिरिजाः ये भजामहरुदित्ये भजामहरुत् श्रद्धाय प्रजज्जवे सुखादये प्रजज्जवे सुखादये तपसे सुखादज इति सुखादये तपसे भन्ददिष्टये धुनिव्रताय भन्ददिष्टय इति भन्दद इष्टये धनुव्रताय तपसे धुनिव्रताय धुनिव्रताय शवास इति शवासे प्रये ये जाता महिना ये च नो स्वयं प्रवित्मना ब्रुवतः ये भजामहरुदित्ये भजामहरुत् क्रत्वा तत्त्वाः को मरुतो नाधृषे आधृषे शवाः आधृष इत्याधृषे शवो दाना मह्ना तदेषामधृष्टासः अधृष्टासो नाद्राजः अद्राजयत्यद्राजः प्राये ये दिवो बृहतः शृण्विरे गिरा सुषुक्वानः सुषुक्वानजति सुषुक्वानः सुभ्वा ये भजामहरुत् सुभ्वा अयति सुभ्वाः ये भजामहरुदित्ये भजामहरुत् न येषामिरे सधस्थे सधस्त इति सधस्थे ईष्ट अग्नजाः येत्या अग्नजो न स्वविद्युतः स्वविद्युत इति स्वविद्युतः प्रस्पन्द्रासाः स्पन्द्रासो धुनीनामिति धुनीनाम् चक्रमे महतो निरोरुक्रमः उरुक्रमः समानस्मात् उरुक्रमयत्युरुक्रमः समानस्मात् सदास एव जामहरुदित्ये एव जामहरुत् यदा अयुक्तात्मना स्वादधिष्णुभिर्विस्पर्धसः स्नुभिर्दिस्नुभिः विस्पर्धसो विमाहसः विस्पर्धस इति विस्पर्धसः विमाहसो जिगाति विमाहस इति विमाहसः जिगाति शेवृधो नृभिः शेवृध इति शेवृधः नृभिर्नृभिः स्वनो नवाः अमावान् रेजगत् अमावानित्यमवान् रेजगद्वृषा द्वेषो यजिस्ताविषः तविषये एव जामहरुदित्ये एव जामहरुत् ये नासहन्तः सहन्तरञ्जत रञ्जतस्वरो ओजिषस्थारश्मानः स्वरो ओजिष इति स्वरो ओजिषः स्थारश्मानो हिरण्यजाः स्थारश्मान इति स्थाः रश्मानः हिरण्यजाः स्वायुधासा इष्पिनाः स्वायुधास इति सुआयुधासाः इष्पिन इति इष्पिनाः अपारोपाः ओ महिमा वृद्धशवसः वृद्धशवसस्त्वेषम् वृद्धशवस इति वृद्धशवसः त्वेषम् शवाः शवो ओपतो अवत्वेव जामहरुत् एव जामहरुदित्ये एव जामहरुत् स्थाता आरोहि हि प्रसीतो सन्दृशि प्रसीतापिति प्रासीतो
सन्दृशिस्थन सन्दृशीति सन्दृशि स्तनते तेनाः नौरुष्यत उरुष्यता निदः निदः शुशुक्वांसः शुशुक्वांसो नाग्नजाः अग्नजजित्यग्नजाः ते रुद्रासाः रुद्रासः सुमाखाः सुमाखा अग्नजाः सुमाखा यति सोमाखाः अग्नजो यथा यथा तु विद्युम्नाः तु विद्युम्ना अहवन्तो तु विद्युम्ना जते तु विद्युम्नाः अवन्त्वेपजामहरुत् एपजामारुदित्ये एपजामहरुत् दीर्घम् पृथु पृथुपप्रथे पप्रथे सत्म पार्थिवम् येषामज्मेषु अज्मेष्वामहः आमहः महः श्रद्धांसि श्रद्धांस्यद्भूतैनसाम् अद्भूतैनसामित्यद्भूता येन साम् अद्वेषो नाः नो मरुतः मरुतो गातुमेतः न एतः न इतनः श्रोता हवम् जरितुरे एपजामहरुत् एपजामारुदित्ये एपजामहरुत् विष्णो ओर्महः महः सामन्यवः समन्यवो योतन समन्यवयतिः समन्यवः योतन स्मद्रथ्याः रथ्यो न दंसनाप अपद्वेषांसि द्वेषांसि तनुतः सनुतरिति सनुतः गन्तानः नो यज्ञम् यज्ञयाः यज्ञयाः सुषमि सुषमीति सुषमि श्रोता हवामरक्षः अरक्षये एपजामहरुत् एपजामारुदित्ये एपजामहरुत् ज्येष्ठा आसो न पर्वतासः पर्वतासो यो ओमनि यो ओमनि दिवि ओमनि यूयम् तस्य प्रचेततः स्यात् प्रचेतस इति प्रचेतसः स्यात् दुर्धर्तः वो निदः दुर्धर्ता वचति दुः दत्तः वः निद इति निदः त्वाम् हि अग्ने प्रथमो मनोतास्याः अस्याधियः धियो अभावो दस्म होता होतेति होता त्वम् सीम् वृषन्न कृणोर्दुष्टरीतु सहाः दुस्तरीत्विति दुस्तरीतु सहो विश्वस्मै सहसे सहध्यै इति सहध्यै अधा होतानि न्यासीदः सीदो इजीयाने यदि ईयानिलः इलस्पदे पद इषयन्नीत्याः ईड्यः सन्निति तन्त्वा नरः प्रथमम् देवयन्ताः देवयन्तो महः देवयन्तजति देवयन्ताः महो राये चितयन्तो अनुग्मन् वृते भयन्तम् वृते वेति वृता इव यन्तम् बहुभिर्वसव्यैः बहुभिरिति बहुभिः वसव्यैस्त्वे रयम् त्वे इति त्वे रयम् जागृवांसाः जागृवांसो जागृवांस इति जागृवांसाः अनुग्मन् कृषन्तमग्निम् दर्शतम् बृहन्तम् वपावन्तम् विश्वः वपावन्तमिति वपावन्तम् विश्वः दिवांसमिति दिवांसम् परम् देवस्य नमासा व्यन्ताः व्यन्तश्रवस्यवाः श्रवस्यवश्रवाः श्रवा आपन्नमृत्तम् अमृतमित्यमृतम् नामानि चिद्धिरे यज्ञयानि भद्राय अन्ते ते रणयन्त सन्दृष्टाविति सान्दृष्टौ त्वाम् वर्धन्ते क्षितयः पृथिव्याम् त्वाम् राजा उभयासो जनानामिति जनानाम् त्वम् त्रातारणे चेत्यो भूः पिता
माता सदम् सदमित् इन्मानुषाणाम् मानुषाणामिति मानुषाणाम् सपर्येण्यः सः स प्रियः प्रियो विक्षु विक्ष्वा अग्निः अग्निर्होता होता मन्द्रः मन्द्रोणि निशासाद ससादा यजीयान् यजीयानिति यजीयान् तन्त्वा त्वा वयम् तमे तम आदि दिवांसम् आदि दिवांसम् दिवांसमुप दिवांसमिति दिवांसम् उपज्ञुबाधाः न्युबाधो नमहता न्युबाधयति न्युबाधाः नमहता सदेम सदेमेति सदेम तन्त्वा वयम् सुध्यो ओणव्यम् सुध्या अयति सुध्याः नव्यः अग्ने सुम्नायवाः सुम्नायवा ईमहे सुम्नयवयति सुम्नायवाः ईमहे देवयन्ताः देवयन्तकिति देवयन्ताः त्वम् विशाः विशो अनयः अनयो दीद्यानः दीद्यानो दिवः दिवो अग्ने बृहता रोचनेन रोचनेनेति रोचनेन विशाङ्कविम् विश्वतिम् शश्वदीनान् नितोषानम् वृषभम् नितोषानमिति नितोषानम् वृषभम् चर्षणीनामिति चर्षणीनाम् प्रेतीशनिमिषयन्तम् प्रेतीशनमिति प्रेतीशनिम् इषयन्तम् पावकम् राजन्तमग्निम् अग्नियजतम् यततम् रयीनामिति रयीनाम् सो अग्ने ईजे शशमे च मर्ताः मर्तो यः यस्ते आनहते आनः समिधा हव्यदा आदिम् समिधेति साम्यधा हव्यदा आदमिति हव्यदा आदिम् आहूतिम् परिवेदा नमोभिर्विश्वा नमोभिरिति नमःभिः विश्वेत् ईत्स्वः स वामा दधते त्वोताः त्वोतयति त्वा ऊतः अस्मा ऊते ऊङ्गित्यो ते महे विधेम नमोभिः नमोभिरग्ने नमोभिरिति नमःभिः अग्ने समिधोता समिधेति साम्यधा उत हव्यैरिति हव्यैः वेदे सूनो सहसः सूनो इति सूनो सहसो गीर्भिरुक्षैः गीर्भिरिति गीर्भिः उक्षैरादे आदे ते भद्राजाम् सुमतो यः तेम सुमतामिति सुमतो यतेमेति यतेम आयः यस्तरन्थ रोदासी इति रोदासी विभासा श्रवोभिश्च श्रवोभिरिति श्रवाभिः च श्रवस्या अस्तरुत्रः तरुत्र इति तरुत्रः बृहद्भिर्वाजैः बृहद्भिरिति बृहद्भिः वाजैस्तवीरेभिः स्थवीरेभिरस्मे रेवद्भिः अस्मे इत्यस्मे रेवद्भिरग्ने रेवद्भिरिति रेवद्भिः अग्ने वितरमिति वितरम् भाहीति भाहि नवद्वासो नवदिति नृपद वसो सदम् वसो इति वसो सदमित् यद्धेहि धेह्यस्मे अस्मे भूरि अस्मे इत्यस्मे भूरि तोकाय तनायाय पश्वः पश्व इति पश्वः पूर्वीर्षाः इषो बृहतीरारे आघाः आरे आघा अस्मे आरे आघा इत्यारे आघाः अस्मे भद्रा अस्मे इत्यस्मे भद्रा सौश्रवसानि तन्तु सन्तिः तन्तु पुरोण्यग्ने अग्ने पुरुधा त्वाया वसूनि त्वायेति त्वाया वसूनि राजन् वसुता आदे ते अस्यामित्यस्याम् पुरोनिः हि त्वे पुरुवार त्वे इति त्वे पुरुवार सन्ति पुरुवारेति पुरुवार सन्त्यग्ने अग्ने वसो विधते राजानि
राजानि त्वे त्वे इति त्वे हरिः ओम् इति चतुर्थाष्टके चतुर्थोऽध्यायः। ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றதான இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ் சமஸ்கிருதம் மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ் சமஸ்கிருதம் தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான ஒரு அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் அளிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திக தர்மம் .org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விஷயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்கள் இதற்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களுடைய சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய் ஜெய் சங்கரா.